व्यसने का दरिद्रता? वर्षणम् अद्यापि प्रचलितम्। सर्वे जनाः उद्विग्नाः। अद्य द्वितीयदिवसः अपि अस्तङ्गतः। स्वयंसेवकाः परिस्थितिं नियन्त्रितुं बहु प्रायतन्तः। किन्तु एषा नैसर्गिका आपत्तिः नैव शून्यीभूता। जनाः बुभुक्षिताः। तस्मिन् काले केवलं दुग्धेन एव क्षुधाशान्तिः शक्या आसीत्। अतिवृष्ट्याम् आश्रयस्य व्यवस्था महत्त्वपूर्णा। उपसार्धसहस्रजनाः आसन्। प्रथमतः एकस्मिन् सुरक्षितस्थले नीत्वा तेषां शिस्तबद्धा व्यवस्था भवति चेत् सर्वेषां कृते नवान्नव्यवस्था शक्या इति उपेन्द्रस्य अन्तिमनिर्णयः भूतः। स्वच्छतापूर्णे निरामये तथा शुष्कवातावरणे जनाः अल्पभोजनं कुर्वन्ति चेत् जन्तुप्रादुर्भावः अपि अशक्यप्रायः। न चेत् नैसर्गिकसङ्कटे अपरा समस्या उद्भवति इति उपेन्द्रः व्यजानीत्। अतः प्रथमतः सर्वान् जनान् पङ्कमयात् स्थलात् दूरं नेतव्यम्। अचिरात् एव उपेन्द्रः उदग्रयानस्य व्यवस्थाम् अकरोत्। तस्मिन् याने केचन जनाः उपविष्टवन्तः। ततः पञ्चानाम् उदग्रयानानां गमनागमनं प्रावर्तत। शनैः शनैः सर्वे जनाः एकस्मिन् सुरक्षितस्थले आगच्छन्। अधुना उपेन्द्रः तेषां विभाजनं कृत्वा समूहान् अकरोत्। शतानां जनानाम् एकः समूहः आसीत्। एतेषां दशानां समूहानां नियन्त्रणम् उपेन्द्रः तथा तस्य 9 सहकारिणः करिष्यन्ति इति द्वितीया योजना आसीत्। आपद्ग्रस्तान् स्वगृहं प्रेषणीयम् इदं यूथपतेः उपेन्द्रस्य दायित्वम् आसीत्। उपेन्द्र, विभाजनं भूतम्। अधुना किं कुर्मः? एकः सुहृत् अपृच्छत्। उत्तमं, शीघ्रमेव उदग्रयाने अपरः सेवकः मुद्गद्विदलं तथा तण्डुलान् आनयिष्यति। तान् स्यूतान् गृह्णीमः। प्रत्येकः समूहप्रमुखः तण्डुलद्विदलौ स्वच्छजलं तथा अन्यां सामग्रीं गृहीत्वा नवान्ननिर्मितिं करिष्यति। सुरक्षितः आश्रयः तथा सुरक्षितं नवान्नम् एतान् बुभुक्षितां दद्मः। दिनद्वयपर्यन्तम् एतान् सर्वान् पुष्णीयात्। एतत् अस्माकं दायित्वम्। अस्माकं संस्था आपद्ग्रस्तान् सस्नेह साहाय्यं करोति। तस्मात् वयं निजकर्तव्यं पूर्णीकुर्मः। सर्वे भयाधीनाः नवान्नं खादित्वा झटिति निद्राधीनाः भविष्यन्ति। उपेन्द्रः उक्तवान्। वयमपि किञ्चित् खादामः। साहाय्यसमये ऊर्जायाः आवश्यकता अस्ति। उपेन्द्रस्य एकः सहकारी अवदत्। सुहृत्, क्षमस्व, किन्तु बुभुक्षितेषु जनेषु अस्माकं खादनम् अयोग्यं खलु। ऊर्जावर्धनार्थं केवलं दुग्धं पिबामः। किन्तु प्रत्येकः समूहप्रमुखः नवान्नं पक्त्वा शबरीवत् वदति चेत् योग्यं भवति। आपद्ग्रस्तानां प्राणरक्षणं करणीयं, न तु स्वस्य पाककलायाः प्रयोगः। अस्मत्प्रमादात् बुभुक्षिताः उदासीनाः न भवेयुः। उप्या, अस्मिन् समये विनोदनं करोषि? दरिद्रः कालः खलु। अहं तु सातत्येन आपन्निवारणार्थं प्रार्थये। सुहृत् सत्रस्तम् अवदत्। व्यसने का दरिद्रता? व्यसने एव मित्रपरीक्षा, जनपरीक्षा, संयमपरीक्षा, दातृपरीक्षा भवति। प्रशिक्षणे वरिष्ठैः पाठितं। विस्मृतः वा? अस्तु, क्रोधशून्येन तथा शान्तमनसा निजकार्यं कुर्मः। उपेन्द्रस्य अस्मात् स्वभावविशेषात् एव सः मित्रप्रियः अभवत्। व्यसनेषु सः सकारात्मकः अस्ति स्म। अतः तस्याः सुहृदाः तेन सह सानन्दं कार्यं कुर्वन्ति स्म। यत्र एते दशकुमाराः सन्ति तत्र न कापि चिन्ता इति संस्थासचिवस्य दृढविश्वासः आसीत्। कलाकोत्तरं 2 सेवकौ उदग्रयाने धान्यानि आनीतवन्तौ। सत्वरम् एव उपेन्द्रं दत्वा सर्वेषाम् आपद्ग्रस्तानां शुभं चिन्तयित्वा तौ निर्गतवन्तौ। उपेन्द्रः तथा अपराः बल्लवाचार्याः
निजसमूहस्य कृते नवान्नम् अपच्यन्त। स्वयंसेवकाः स्वस्य कार्यं कुर्वन्ति, अत एव अस्याः संस्थायाः प्रशंसा भवति स्म। रात्रौ सर्वे जनाः नवान्नं खादित्वा सुरक्षितभावनया वार्तालापम् अकुर्वन्। केचन जनाः निद्राधीनाः, केचन जनाः तु नीचरवेण अन्त्याक्षरीक्रीडाम् आरब्धवन्तः। उपेन्द्रः इदं प्रपश्य अस्मयत्, किन्तु तस्य स्मितं किञ्चित् कालात् अनन्तरम् अस्तङ्गतम्। तत्र शुष्के स्वच्छे स्थाने एकस्मिन् कोणे 4 जनाः गुटखाचूर्णं खादन्तः आसन्। अस्यां भयङ्कराम् आपदि अपि केचन जनाः व्यसनं न विस्मरन्ति। उपेन्द्रः तेभ्यः अकुप्यत्, किन्तु प्रथमं संयमेन तत्र गत्वा अपृच्छत्, भोः महाभागाः, किं कुर्वन्ति भवन्तः? आगच्छ आगच्छ, रे निस्सर, अस्माकं प्राणरक्षकः आगतः। तव उपकारः अस्ति खलु, अस्मत्कृते तु त्वं परमेश्वरः असि। तव सर्वाः मनोकामनाः पूर्णी भविष्यन्ति। अस्माकं शुभाशयाः सन्ति। बहु बहु धन्यवादाः। एकः अब्रवीत्, मया उपकृताः भवन्तः, किन्तु भवद्भिः अपकृतः अहम्। किमर्थं भोः, किम् अभवत्? सम्प्रति भवन्तः व्यसनाराधनां कुर्वन्ति, उपेन्द्रः उक्तवान्। किन्तु व्यसने का दरिद्रता? अहम् अहोरात्रम् इदं चूर्णं खादामि, तथापि निरोगी अस्मि। परन्तु अस्य दुष्परिणामः शनैः शनैः भवति। इदं हानिकारकम् अस्ति। अधुना भवान् चूर्णं खादित्वा ष्ठीवन्ति, तस्मात् अस्मिन् शुष्के स्वच्छे स्थाने जन्तुसंसर्गः भविष्यति। किम् अस्य दायित्वं भवन्तः स्वीकुर्वन्ति वा? चिन्ता मास्तु, दूरे गत्वा ष्ठीवामः, परन्तु चूर्णं तु खादामः। उपेन्द्रः तस्य वाक्यं पूरयितवान्। न किमपि चूर्णं खादन्तु, तत् सर्वेषां कृते रोगकारकम्। शीघ्रमेव सर्वाणि परिवेष्टकानि मह्यं ददतु। इत्युक्त्वा उपेन्द्रः तस्य हस्तात् बलेन मद्यकुपीं तथा च परिवेष्टकं गृहीतवान्। तदा सः मनुजः उपेन्द्राय अकुप्यत्। सः मद्यपः पूर्वमेव व्यसनाधीनः आसीत्। तस्य व्यसनासक्तिः वृद्धा जाता। विशिष्टे समये विशिष्टमात्रं मद्यं न प्राप्यति चेत् एतत् प्रकारकाः व्यसनासक्ताः पशुवत् व्यवहरन्ति। अयं मनुष्यः अपि व्यसनासक्तिं नियन्त्रितुम् असमर्थः भूतः। उपेन्द्रः तस्मै कुपीं दत्तवान्। अल्पं मद्यं पीत्वा सः शान्तः भूतः। मद्यपरिणामात् सः निद्राधीनः। उपेन्द्रः कुपितः एव आसीत्। अरे, स्वयंसेवकोऽस्मि, न तु अस्य दासः इति विचिन्त्य सः सकोपं ततः अगच्छत्। निशोत्तरं 9 दिवसः प्राकाशत्। दशकुमाराः आरात्रि जागृताः आसन्। ते सर्वेषाम् अविरतां सेवाम् अकुर्वन्, तथापि श्रान्ताः न अभवन्। इयमेव सकारात्मकता, मानवता, कार्यनिष्ठा ईश्वरेण दृष्टा। अविरतं वर्षणम् अद्य शून्यीभूतम्। नैसर्गिकं व्यसनम् असरत्। गगनं निरभ्रं भूतम्। दशकुमाराः आनन्दिताः। किन्तु अस्मात् प्रसङ्गात् ते अवगतवन्तः। नैसर्गिके व्यसने मित्रपरीक्षा, जनपरीक्षा, संयमपरीक्षा, दातृपरीक्षा भवति एव, तथा च मानवस्य दुर्व्यसनस्य परीक्षा अपि भवति। व्यसनाधीनता न केवलं व्यसनाधीनाय प्राणहारका, अपि तु सर्वस्मै एव प्राणहारका, भयङ्करा अस्ति। तस्मात् एकः एव विचारः निष्कृष्टः। व्यसने का दरिद्रता? न कापि दरिद्रता, केवलं तत् व्यसनं निसर्गनिर्मितं स्यात्, न तु मानवनिर्मितम्।